अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः परमहंसः ब्राह्मभक्तान् नाथ त्वं मम सर्वस्वः इति गीतं गातुम् उक्तवान् इत्यतः ब्राह्मभक्ताः तद्गीतं गायन्तः सन्ति नाथ त्वं मम सर्वस्वः प्राणाधारः सारस्य सारः इदानीं परमहंसः स्वयं गायन्नस्ति नीलमणिरिति वदन्ति यशोदा यत् तव रूपं नर्तयति स्म श्यामे करालवदने तत् रूपं त्वया कुत्र गूहितमस्ति इदं गीतं श्रुतवता केशवसेनेन ईदृशमेव अन्यदेकं गीतं रचितमस्ति ब्राह्मभक्ताः वाद्यैः साकं तद्गीतं गायन्तः सन्ति ब्राह्मभक्ताः इदानीम् अन्यदेकं गीतं गायन्तः सन्ति अन्तर्यामिनि अम्ब सदा मम अन्तः जागरिते अहर्निशि मां तव उत्सङ्गे स्थापयित्वा पालयसि अमुं मधमसुतं प्रति कुतः एतावती तव प्रीतिः अहो त्वमेकरीत्या प्रेमपगला सर्वदा मयि तव आदरः भवति सर्वदा त्वं मां दृढं गृह्णासि पाययसि अमृतं श्रावयसि मधुरकथाः निरवधि अविचारे मयि तव कियती प्रीतिः उद्धृतवती असि मां पतितोद्धारिणी त्वं अधुना मया सारः ज्ञातः माता मदीया अहं मात्रीयः चलामि सुपथे सदा शृणोमि तव वाणीं कृतवानहं मातुः स्तन्यपानम् अभवं वीरबलवान् जय ब्रह्मसनातनि इति गायामि अहमानन्देन परमहंसः
संप्रति हरिनाम गौरांगस्य नाम च गायन् ब्राह्मभक्तैः साकं नृत्यन्नस्ति।